ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान शृण्वन्नोतिभिः सेदसादनं श्रीमन्महागणाधिपमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवि नारायणि नमोऽस्तु ते। ओं श्री लक्ष्मीनारायणाभ्यां नमः, उमामहेश्वराभ्यां नमः, वाणी हिरण्यगर्भाभ्यां नमः, शुजे पुरन्दराभ्यां नमः, अरुन्धती वसिष्ठाभ्यां नमः, श्री सीतारामाभ्यां नमः, इष्टदेवता श्री लक्ष्मीनारसिंहस्वामिने नमः। ओं मातृदेवो भव, पितृदेवो भव, आचार्यदेवो भव, अतिथिदेवो भव, सर्वेभ्यो महाजनेभ्यो ब्राह्मणेभ्यो वेदविद्भ्यो नमो नमः। ओं आजम्य प्राणानाजम्य हस्तं प्रक्षाल्य, ओं आजम्य प्राणानाजम्य हस्तं प्रक्षाल्य, ओं केशवाय स्वाहा, ओं नारायणाय स्वाहा, ओं माधवाय स्वाहा, पुनः हस्तं प्रक्षाल्य, ओं गोविन्दाय नमः, विष्णवे नमः, मधुसूदनाय नमः, त्रिविक्रमाय नमः, वामनाय नमः, श्रीधराय नमः, ऋषिकेशाय नमः, पद्मनाभाय नमः, दामोदराय नमः, संकर्षणाय नमः, वासुदेवाय नमः, प्रद्युम्नाय नमः, निरुद्धाय नमः, पुरुषोत्तमाय नमः, अधोक्षराय नमः, नारसिंहाय नमः, अच्युताय नमः, जनार्दनाय नमः, उपेन्द्राय नमः, हरये नमः, श्री कृष्णाय नमः, श्रीकृष्णपरब्रह्मणे नमो नमः। ओं उत्तिष्ठन्तु भूतपिशाचाः एते भूमिभारकाः एतेषामविरोधेन ब्रह्मकर्म समारभे। ओं दैवी गायत्रीः छन्दः प्राणायामे विनियोगः। ओं भूः, ओं भुवः, ओं शुभः, ओं महः, ओं जनः, ओं तपः, ओं सत्यो, ओं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओमापो ज्योतिरसोऽमृतं ब्रह्म भूर्भुवः सुवरो मम यजमानस्य उपात्त समस्तदक्षे द्वारा श्री परमेश्वर उद्दिश्य श्री परमेश्वर प्रीत्यर्थो शुभाभ्यां शुभे शोभने मुहूर्ते श्री महाविष्णोराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्धे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखंडे मेरोर्दक्षिणदिग्भागे श्रीशैलस्य वायव्यप्रदेशे कृष्णागोदावर्योर्मध्यप्रदेशे श्री शारदा लक्ष्मी नारसिंहस्वामी देवस्थान सन्निधौ अस्मिन् वर्तमान व्यावहारिक चांद्रमानेन श्री प्रभवादि षष्ठी संवत्सराणां मध्ये श्री विश्वावसुनाम संवत्सरे दक्षिणायने शरदृतौ कार्तीक मासे कृष्णपक्षे त्रयोदश्योपरि चतुर्दश्यां तिथौ वासरौ वासरस्तु भौमवासरयुक्तायां स्वाति नक्षत्रयुक्तायां शुभयोग शुभकरण एवं गुणविशेषण विशिष्टायां अस्यां शुभतिथौ श्री परमेश्वर उद्दिश्य श्री परमेश्वर प्रीत्यर्थं उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखौ नृसिंहं भीषणं भद्रं मृत्योर्मृत्युर्नमाम्यहम् वज्रनखाय विद्महे तीक्ष्णदग्गुष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात्। ओं श्री महालक्ष्मी समेत नारसिंहस्वामिने नमः। ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनं नवरत्नखचित हेम विराजित सुवर्ण सिंहासनार्थे अक्षतान् समर्पयामि। ओं श्री लक्ष्मीनारसिंहाय नमो नमः। पादयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे शुद्ध आजमनीयं समर्पयामि अथ शुद्धोदक स्नानम्। ओम अभोष्ठामजो भुवस्थान ऊर्जे तथातनः महेरणाय रक्षसे यो वश्वतपोरसस्तस्य भार्य देहनः वसुधीरव मातरः तस्मारङ्गमामभोयस्सक्षुजा यजिन्वध आपो जनयथा जनः। ओम हिरण्यवर्णाश्रयः पावकायासु जातः कश्यपोजास्मिन्द्रः अग्नेया गर्भन्धरे विरूपास्ताना पश्यग्स्योना भवन्तु या सागुं राजा वरुणो जातिमध्ये सत्यानृते अवपश्यञ्जनानां मधुश्रुतश्रुतयोजाः पावकास्ताना पश्यग्स्योना भवन्तु
यासान् देवादिविगृह्णन्ति भक्षय्या अन्तरिक्षे बहुधा भवन्ति याः पृथिवीं पयसो हन्दन्ति शुक्रास्ताना पश्यग्स्यो न भवन्तु ओम शिवेन माचिक्षुषा पश्यता पश्चिमजा तनुवोपस्पृश तत्त्वजं मे सर्वागं अग्नेगं रप्सुषदो हवे भोमजिवर्चो बलमोजो निधत्ता श्रीलक्ष्मीनारसिंहस्वामिने नमो नमः इति शुद्धोदक स्नानं समर्पयामि अनन्तरं पञ्चामृत स्नानं प्रथमतः आप्यायस्वेति क्षीरं ओम आप्यायस्व समेतु ते विश्वतः सोमवृष्णियो भवावाजस्य संगधे सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्व मां भवोद्भवाय नमः श्रीलक्ष्मीनारसिंहस्वामिने नमो नमः इति क्षीरस्नानं समर्पयामि क्षीरस्नानानन्तरं शुद्धोदकं समर्पयामि क्षीरस्नानं समर्पयामि क्षीरस्नानानन्तरं शुद्धोदकं समर्पयामि ओम कल्याणाद्भुतगात्राजकामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय मङ्गलो श्रीलक्ष्मीनारसिंहाय नमो नमः आनन्दकर्पूरनीराजनन्दर्शयामि नमस्करोमि नारसिंहस्वामी वरद गोविंद गोविंद जय बोलो श्री लक्ष्मी नृसिंह भगवान की जय अनंतर दधिक्राविण्येति दधि ओम दधिक्राविण्यो अकारिढं जिष्णोरश्वस्य वाजिनः सुरभिनो मुखाकरत्प्रणायोगुं सितारिषतु वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्व भूतदमनाय नमो मनोन्मनाय नमः ओम श्री लक्ष्मीनारसिंहस्वामिने नमो नमः इति दध्नास्नपयामि दधिस्नानानन्तरं शुद्धोदकं समर्पयामि दधिस्नानानन्तरं शुद्धोदकं समर्पयामि अनन्तरं शुक्रमसीति आज्ञो ओम कल्याणाद्भुतगात्राजकामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय मङ्गलो श्रीलक्ष्मीनृसिंहाय नमो नमः आनन्ददिव्य नीराजनन्दर्शयामि नीराजनानन्तरे शुद्धाय मनीयं समर्पयामि नमस्करोमि जय श्रीलक्ष्मीनारसिंहवरद गोविन्द अनन्तर शुक्रमसीति आज्ञो ओम शुक्रमसि ज्योतिरसि तेजोसि देवो वस्सवितोत्पुनात्पच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः ओम अघोरेभ्यो तघोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यः सर्वशर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः ओम श्री लक्ष्मीनारसिंहस्वामिने नमो नमः इति आज्ञस्नानं समर्पयामि आज्ञस्नानानन्तरं शुद्धोदकं समर्पयामि आज्ञस्नानानन्तरं शुद्धोदकं समर्पयामि अथ मङ्गलनीराजनौ ओम वेद वेदांत वेद्याय मेघश्यामलमूर्तये पुंसां मोहनरूपाय पुण्यश्लोकाय मंगलो सन्ततश्रीरस्तो समस्त सन्मंगलानि भवन्तो नित्यश्रीरस्तो नित्य मंगलानि भवन्तो जय श्री लक्ष्मी नरसिंहस्वामी वरद गोविंद ओम मधुवातारितायते मधुक्षरन्ति सिन्धवः माध्वीर्णः सन्त्वोषधीः मधुनक्तमुतोषसि मधुमत्पार्थिवगुम्रजः मधुद्यौरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमागुमस्तु सूर्यः माध्वीर्गावो भवन्तु नः तत्पुरुषाय विद्महे महादेवाय धीमहि
तन्नो रुद्रः प्रचोदयात्। ओम श्री लक्ष्मीनारसिंहाय नमः इति मधुस्नानं समर्पयामि। मधुस्नानानन्तरं शुद्धोदकं समर्पयामि। मधुस्नानानन्तरं शुद्धोदकं समर्पयामि। अथ स्वादुपवस्वेति शर्करः। विष्णुर्विचक्रमे त्रेधानि दधे पदं समूढमस्य पागुं सुरे। विष्णुर्विष्णुर्विष्णुर्विष्णुर्विष्णुः। अथ स्वादुपवस्वेति शर्करः। ओम स्वादुपवस्व दिव्याय जन्मने स्वादुरिन्द्राय सुहवीतु नाम्ने स्वादुर्मित्राय वरुणाय वायवे बृहस्पतये मधुमाङ्गदाभ्यः। ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्म शिवो मे अस्तु सदा शिवो। ओम श्री लक्ष्मीनारसिंहस्वामिने नमो नमः इति विशेष शर्करस्नानं समर्पयामि। शर्करस्नानानन्तरं शुद्धोदकं समर्पयामि। शर्करस्नानानन्तरं शुद्धोदकं समर्पयामि। अथ मङ्गलनीराजनौ। ओम मंगलं गोसलेन्द्राय महनीय गुणात्मने चक्रवर्ती तनोजाय सार्वभौमाय मंगलं वेद वेदांत वेद्याय मेघश्यामलमूर्तये पुंसां मोहन रूपाय पुण्यश्लोकाय मंगलं। श्री लक्ष्मीनृसिंहाय नमो नमः। आनंदकर्पूर नीराजनं दर्शयामि रक्षां धारयामि नमस्करोमि। जय श्री लक्ष्मीनारसिंहस्वामी वरद गोविंद। अथ फलोदकौ। अथ नारिकेलौ। ओम याः फलनीर्या फला पुष्पायाश्च पुष्पिणीः बृहस्पति प्रसूदास्तानो मुञ्चन्त्वको हसः। फलं मनोरथबलं पुत्रपौत्र प्रवर्धनौ यस्मात् तस्मात् शिवं मे स्यात् अतः शान्त्यो प्रयच्छ मे। श्री लक्ष्मीनारसिंहाय नमो नमः इति नारिकेल जलस्नानं समर्पयामि। अनन्तरं शुद्धोदकं समर्पयामि। ओम फलं मनोरथबलं पुत्रपौत्र प्रवर्धनो यस्मात् तस्मात् शिवं मे स्यादनः शान्तिं प्रयच्छ मे। श्री लक्ष्मीनृसिंहाय नमो नमः। फलोदकं समर्पयामि। अनन्तरं शुद्धोदक स्नानं समर्पयामि। अनन्तरं मङ्गलनीराजनौ। ओम सम्राजञ्च विराजञ्च विश्रेर्याजनो गृहे लक्ष्मीराष्ट्रस्य या मुखे तया मासगुं सृजामसे सन्ततश्रीरस्तु समस्त सन्मङ्गलानि भवन्तु। नीराजनं दर्शयामि रक्षां धारयामि नमस्करोमि। जय श्री लक्ष्मीनारसिंहवरद गोविन्द। अनन्तरं विशेषद्रव्याभिषेको। ओम अस्य श्रीरुद्रस्य प्रश्नस्य अघोर ऋषिः अनुष्टुप् छन्दः सङ्कर्षणमूर्तिस्वरूपो योऽसावादित्यः परमपुरुषः स एष रुद्रो देवता अग्निक्रमिष्टकायागुम् एकवार रुद्रपारायणविधानेन लक्ष्मीनृसिंहस्वामी अभिषेके विनियोगः। ओम अग्निहोत्रात्मने अंगुष्ठाभ्यां नमः। दर्शपूर्णमासात्मने दर्जनेभ्यां नमः। चातुर्मास्यात्मने मध्यमाभ्यां नमः। निरूढवशबन्धात्मने अनामिकाभ्यां नमः। ज्योतिष्ठोमात्मने कनिष्ठिकाभ्यां नमः। सर्वकृत्वात्मने करतलकरपृष्ठाभ्यां नमः। अग्निहोत्रात्मने हृदयाय नमः। दर्शपूर्णमासात्मने शिरसे स्वाहा। चातुर्मास्यात्मने शुकायै वषड। निरूढवशबन्धात्मने कवचाय हो। ज्योतिष्ठोमात्मने नेत्रत्रयाय भूषण। सर्वकृत्वात्मने अस्त्राय भट। भूर्भुवस्वरोमिति दिग्बन्धः। ध्यानौ। ओम
ఓం ధ్యానో ఓం ఆపాదాల నభస్థలాంత భౌర బ్రహ్మాండమా విస్ఫురత్ జ్యోతిస్ఫాటికలింగమౌలి విలసత్ పూర్ణేందువాంతామృతై అస్తోకాప్రతలోకమీకపురుషం రుద్రానువా కాంచమధ్యాజేద్దీప్సిత సిద్ధయే ద్రౌపదం విప్రోభిషించేత్ శివో బ్రహ్మాండవ్యాప్తదేహాపసర హిమరుజా భాసమాన భుజంగైః కంఠే కాలాః కపర్దాః కలితశశికలాశ్చండకోదండ హస్తాః త్ర్యక్షారుద్రాక్షమాలా సులలితవపుఃశాంభవ మూర్తిభేదాः రుద్రాశ్రీ రుద్రసూక్త ప్రకటిత భవాన్ ప్రయచ్చంతు సౌఖ్యం ఓం శంభవే నమః ఓం ఓం నమో భగవతే రుద్రాయ ఓం నమస్తే రుద్రమన్యవౌతో దైశవే నమః నమస్తే అస్తు ధన్వనే బాహుభ్యాముదతే నమః యా దైషు శివతమా శివం బభూవతే ధనుః శివాశరవ్యాయాదవతయానో రుద్రమృడయ యా తే రుద్రశివ తనూరఘౌరా పాపకాశిని తయానస్తనువాశంతమజా గిరిశంతాభిజాకశీః యామిషుంగిరిశంతహస్తేపి వర్ష్యస్తవే శివాంగిరిత్రతాంగురుమాహి గుంసేః పురుషం జగతో శివేన వచసాత్వా గిరిశాచ్ఛావదామసి యథా నః సర్వమిజ్జగదయక్ష్మగుం సుమన అసతో అధ్యవోదధివక్తా ప్రథమో దైవ్యోభిషకో అహేగుశ్చ సర్వాణ్యంభయన్ సర్వాశ్చగాతు ధాన్యః అసౌ యస్తామ్రో అరుణౌ తమభ్రుస్సు మంగళః ఏ చేమాగుం రుద్రా అభితో దిక్షు శ్రితా సహస్రశో వైశాగుం హేడైమహే అసవ్యో వసర్పతి నీలగ్రీవో విలోహితః ఉతైరంగోపా అదృశన్నదృశన్నుదహార్యః ఉతైనం విశ్వాభూతారసదృష్టో మృడయాతిరః నమో అస్తు నీలగ్రీవాయ సహస్రాక్షాయ పీడుషే అథోజేయస్య సత్వానో హందేభ్యో కరన్నమః ప్రముంచధన్వనస్త్వముభయోరార్త్నియోర్జ్యాం యాష్టతే హస్తైషువః పరాతా భగవో వప అవదత్యధనుస్త్వగం సహస్రాక్షసతే శుధే నిశీర్య శల్యారాం ముఖా శివో నః సుమనా భవ విజ్యంధనుః కబర్దినా విశల్యో బాణవాగుం ఉత అనేషన్నస్యేషవ ఆభురస్య రిషంగధిః యాతే హేతుర్మీడుష్టమహస్తే బభూవతే ధనుః తయాస్మాన్ విశ్వతస్త్వయక్ష్మజా పరిభుజా నమస్తే అస్త్వాయుధాయ నాతరాయ దృష్ణవే ఉభాభ్యాముదతే నమో బాహుభ్యాంతవ ధన్వనే పరితే ధన్వనో హేతిరస్మాన్ వృణక్తు విశ్వతః అథోజేషు దిస్తవారే అస్మన్నిధేహితో శంభవే నమః ఓం నమస్తే అస్తు భగవన్ విశ్వేశ్వరాయ మహాదేవాయ త్రయంబకాయ త్రిపురాంతకాయ త్రికాగ్నికాలాయ కాలాగ్నిరుద్రాయ నీలకంఠాయ మృత్యుంజయాయ సర్వేశ్వరాయ సదాశివాయ శ్రీమన్మహాదేవాయ నమః ఓం నమో హిరణ్యబాహవే సేనాన్యే దిశాంచ పతగే నమో నమో వృక్షేభ్యో హరికేశేభ్యః పశూనాం పతగే నమో నమః సస్పింజరాయ తుషీమతే పథీనాం పతగే నమో నమో బభ్లుషాయ వివ్యాధినేన్నానాం పతగే నమో నమో హరికేశాయోపవీతినే పుష్టానాం పతగే నమో నమో భవస్య హేత్యై జగతాం పతగే నమో నమో రుద్రాయ తదా వినే క్షేత్రాణాం పతగే నమో నమః సూతాయ హంత్యాయ వనానాం పతగే నమో నమో రోహితాయ స్థపతగే వృక్షాణాం పతగే నమో నమో మంత్రిణే వాణిజాయ కక్షాణాం పతగే నమో నమో భువంతగే వారివస్కృతాయౌషధీనాం పతగే నమో నమ ఉచ్చైర్ఘోషాయ క్రందయతే పత్తీనాం పతగే నమో నమః కృష్ణవీతాయ ధావతే సత్వనాం పతగే నమః ఓం నమః సహమానాయ వ్యాధినా వ్యాధినీనాం పతగే నమో నమః కకుభాయ నిషంగిడే స్తేనానాం పతగే నమో నమో నిషంగిర ఇషుధిమతే తస్కరాణాం పతగే నమో నమో వంజతే పరివంజతే స్థాయూనాం పతగే నమో నమో నిచేరవే పరిచరాయారణ్యానాం పతగే నమో నమః సృకావిభ్యో జిఘాగుం సద్భ్యో ముష్ణతాం పతగే నమో నిమోసిమద్భ్యో నక్తంజరద్భ్యః ప్రగృంతానాం పతగే నమో నమ ఉష్ణీషినే గిరిచరాజ కులుంజానాం పతగే నమో నమ ఇషుమద్భ్యో ధన్వావిభ్యశ్చ వో నమో నమః ఆతన్వానేభ్యః ప్రతిదధానేభ్యశ్చ వో నమో నమః
आयच्छद्भ्यो विसर्यद्भ्यश्च वो नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो नमः आसीनेभ्यः शयानेभ्यश्च वो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमः सभाभ्यः सभापतिभ्यश्च वो नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः ओम नमः व्याधिनेभ्यो विविध्यन्तेभ्यश्च वो नमः उगराभ्यस्तृगुंहतेभ्यश्च वो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो गणेभ्यो गणपतिभ्यश्च वो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो रथिभ्यो रथेभ्यश्च वो नमो रथेभ्यो रथपतिभ्यश्च वो नमः सेनाभ्यः सेनानिभ्यश्च वो नमः क्षत्रुभ्यः संग्रहीतृभ्यश्च वो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमः इषुकृद्भ्यो धन्वकृद्भ्यश्च वो नमो मृगजिभ्यश्वनिभ्यश्च वो नमश्वभ्यश्वपतिभ्यश्च वो नमः ओम नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च श्रुतिकण्ठाय च नमः कपर्दिने च व्युप्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च विविष्टाय च नमो मीडुष्टमाय च शुभते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नमः आशवे चाजिराय च नमः शीघ्रियाय च शीभ्याय च नमः ऊर्व्याय च वस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च अपगल्भाय च नमो जघन्याय च बुद्धियाय च नमः सोभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय च अवसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय च आशुरथाय च नमः शूराय च अवभिन्दते च नमो वर्मिणे च वरूधिने च नमो बिल्विने च कवचने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हरण्याय च नमो दृष्टवे च प्रभृशाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने चेषुधिमते च नमस्तीक्ष्णेशवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः स्तुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः सूद्याय च सरस्याय च नमो नाट्याय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईध्रियाय च तप्याय च नमो वात्याय च रेश्म्याय च नमो वा स्तव्याय च वास्तुपाय च ओम नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च कूल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतात्याय च लात्याय च नमः षष्ठ्याय च भेन्याय च नमस्तिगत्याय च प्रवाह्याय च ओम नमः इरिण्याय च प्रपथ्याय च नमः किगुंशिलाय च क्षयनाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमः स्तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेश्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय च लप्याय च नमः ऊर्व्याय च सूर्म्याय च नमः
पर्ण्याय च पर्ण सद्याय च नमो बगुरमाणाय चाभिघ्नते च नमः आख्खितते च प्रक्षितते च नमो वह्किरिकेभ्यो देवानागं हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वत्केभ्यो नमः निर्हतेभ्यो नमः मेवत्केभ्यः द्रापे अन्धतस्पदे दरिद्रन्नीललोहिता येषां पुरुषाणामेषां पशूनां माभेर्मा रोमो येषां किञ्चना ममतो या ते रुद्रशिवा तनोः शिवा विश्वाः भेषते शिवा रुद्रस्य भेषते दया नो मृडजीवसे इमागं रुद्राय तवसे कवर्दिने क्षयद्वीराज प्रभरामहे मत्यो यथा नश्यमसद्विपदे चतुष्पदे विश्वं पुष्टो ग्रामे अस्मिन्ननातुरो मृडानो रुद्रोतनो मयस्कृधि क्षयद्वीराज नमसा विधेमते यच्छञ्जयोश्च मनुरायजे पिता तदश्याम तव रुद्रप्रणीतौ मानो महान्तमुतमानो अर्भकं मानवुक्षन्त मुतमानवुक्षितो मानोवधीः पितरं मोतमातरं प्रियामानस्तनुवो रुद्ररीरिषः मानस्तोके तनये मान आयुषिमानो गोषुमानो अश्वेषुरीरिषः वीरान्मानो रुद्रभामितो वधीर्हविष्मन्तो नमसा विधेमते आरात्ते गोघ्न उदपूरुषघ्ने क्षयद्वीराय सुम्नमस्मेते अस्तु रक्षा च नो अधिजदेव ब्रूह्यथा च नः शर्म यच्छः द्विबर्हाः स्तुहि श्रुतङ्गर्तसतं युवानं मृगन्न भीम मुपहत्नुमुग्रौ मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निवपन्तु सेनाः परिणो रुद्रस्य हेतुर्वृणक्तपरित्वेषस्य दुर्मतिरखायोः अवस्थिरा मघवद्भ्यस्तनुष्वमीढ्वः तोकायतनयाय मृडय मेडुष्टपशुवतव शिवो नः सुमना भव परमे वृक्षायुधन्निधाजकृत्तिं वसानाचरपिनाकौ बिभ्रदागहि विकिरितविलोहितनमस्ते अस्तु भगवः यास्ते सहस्रगुं हेतयोऽन्यमस्मन्निव बन्धुताः सहस्राणि सहस्रधा बाहुवोस्तव हेतयः तासामीशानो भगवः पराचीनामुखाकृति सहस्राणि सहस्रशोजे रुद्र अधिभूम्यां तेढागुं सहस्रयोजने वधन्वानि तन्मसे अस्मिन्महत्यर्नवेऽन्तरिक्षे भवाधे नीलग्रीवाश्रुतिकण्ठाः शर्वादः क्षमाचराः नीलग्रीवाश्रुतिकण्ठादिवगो रुद्र उपश्रिताः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिकासः कपर्दिनः ये अन्येषु विविध्यन्ति पात्रेषु पिबतो जनानो ये पथां पथिरक्षैलभृतायव्युदः ये तीर्थानि प्रचरन्ति सृकावन्तो निषङ्गिनः य एतावन्तश्च भूयागुंसश्च दिशो रुद्रा वितस्थिरे तेढागुं सहस्रयोजने वधन्वानि तन्मसे नमो रुद्रेभ्यो ये पृथिव्यां ये एन्तरिक्षे ये दिवि येषामन्नं वातो वर्षविषवस्तेभ्यो दश प्राचेर्दश दक्षिणा दश प्रदेचेर्दशोदीचेर्दशोर्ध्वास्तेभ्यो नमस्तेनो मृडयन्तु ते यन्विष्मो यश्च नो द्वेष्टितं वो जम्भे दधामि ओम त्र्यंबकै यजामहे सुगंधिं पुष्टिवर्धनो उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीय मामृतात् यो रुद्रो अग्नौ यो अप्सु यवोषधीषु यो रुद्रो विश्व भुवना विवेश तस्मै रुद्राय नमो अस्तु एते सहस्रमैदं पाशा मृत्योमर्त्याय हन्तवे तानि यज्ञस्य मायया सर्वान् वयजामहे मृत्यवे स्वाहा प्राणानां ग्रन्थिरसि रुद्रो मा विशान्तकः तेनान्नेनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदाशिवो सर्वापमृत्युर्नश्यत्वायुर्वर्धतां दीर्घमायुः
ओम शंज मे मयश्च मे प्रियंज मे नु कामश्च मे सौमरसश्च मे भद्रंज मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणंज मे यन्दाज मे धर्ताज मे क्षेमश्च मे धृतिश्च मे विश्वंज मे महश्च मे संविच्च मे ज्ञात्रंच मे सूश्च मे प्रसूश्च मे शीरंच मे लयश्च मार्तंच मे मृतंच मे यक्ष्मंच मे नः मयच्च मे देवादुश्च मे दीर्घायुत्वंच मे न मित्रंच मे भयंच मे सुगंज मे शयनंच मे सूषाज मे सुदनंच मे ऊर्च मे ओम शांति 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 ओम सहस्रशीर्षा पुरुषः सहस्राक्ष सहस्रपाद सभोमिं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलो पुरुष एवेदकं सर्वो यद्भूतं यच्च भव्यो उतामृतत्वस्येषानः यदन्नेनातिरोहते एतावानस्य महिमा अतोऽज्ञायागश्च पौरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्धौ दैत्पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं जक्रामत शासनानशने अभि तस्मात् विराड जायत विराजो अधिपूरुषः स जातोऽत्यरिच्यत पश्चात् भूमिपथो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तोऽस्यासीदाज्ञो ग्रीष्म इद्मः शरद्धविः सप्तास्यासन् परिधयः त्रिसप्तसमिदः कृताः देवा यद्यज्ञं तन्वानाः अबध्रन् पुरुषं पठो तै यज्ञं बर्हिषि प्रोक्षन् साध्यार्षयश्च ये तस्मात् यज्ञात् सर्वहुतः संभृतं वृषदाज्ञो पशुगस्तागश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये तस्मात् यज्ञात् सर्वहुतः ऋचः सामानजग्निरे छन्दागुंसिजग्निरे तस्मात् यतस्तस्मादजायत तस्मादश्वाजायन्त एकेचो भयाततः गावो हजग्निरे तस्मात् तस्माज्जाता जावयः यत्पुरुषं यततः कटिधा व्यकल्पयन् मुखं किमस्य गौ बाहु कावोरूपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरोदरस्य यद्वैश्यः पद्भ्यागुं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणात् वायुरजायत नाभ्यासीदन्तरिक्षो शीर्ष्णोद्यौ समवर्तत पद्भ्यां भूमिर्दिशः श्रोत्रात् तथा लोकागुम्बकल्पयन् वेदाहमेतं पुरुषं महान्तो आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन् यदास्ते धाता पुरस्ताद्यमुदा जहार शक्रः प्रविद्वान् प्रतिशश्चतस्रः तमेवं विद्वानमृतैः भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनाकं महिमानः सजन्ते यत्र पूर्वे साध्याः सन्ति देवाः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् ॐ श्रीं हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्दे जङ्गामश्वं पुरुषानहो अश्वपूर्वामृतमध्यामस्ति नादप्रबोधिनीं श्रियं देवेमुपक्वदे श्रीर्मा देवेर्जुषतां कांसोऽस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहो बह्वदे श्रियो चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवदुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽधबिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या उपैतुवान् देवसखः कीर्तिश्च वरिणा सह
प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे क्षुत्पिपासामलाञ्ज्येष्ठामलक्ष्मीर्नाशयाम्यह अभूतिमसमृद्धिं च सर्वान् निर्नुत मे गृहात् गन्धद्वारान्दुराधरुढां नित्यपुष्टां करीषिणीम् ईश्वरीगुं सर्वभूतानां तामिहो बह्वदे श्रियो श्रीर्मे भजतो अलक्ष्मीर्मे नश्यतो मनसः काममागोदिं वाचः सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपसृजन्तु स्निग्धानि चिक्लीतवस मे गृहे निजदेवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावह आर्द्रां यः करिणीं यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां मावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽश्वान् विन्देजं पुरुषानहो महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् ॐ यस्ते मन्यो वीधद्वज्रसायकसहोजः पुष्यति विश्वामानुषको साह्यामदा समार्यन्वजायुज सहस्कृतेन सहसा सहस्वता मन्युरिन्द्रो मन्युरेवासा देवो मन्युर्होता वरुणो जातवेदाः मन्युं विशा ईळते मानो शीर्या पाहिनो मन्यो तपासा सजोषाः विष्णुर्विचक्रमे त्रेधा निदधे पदौ समूढमस्य पागुंसुरे विष्णुर्विष्णुर्विष्णुर्विष्णुः ॐ नारसिंहो महासिंहो दिव्यसिंहो महाबलः उग्रसिंहो महादेवस्तम्भजग्रोग्रलोचनः रौद्रः सर्वाद्भुतः श्रीमान् योगानन्दस्त्रिविक्रमः हरिः कोलाहलश्चक्रे विजयो जयवर्धनः पञ्चानन परब्रह्म जाघोरो घोरविक्रमः ज्वलन्मुखो ज्वालमाली महाज्वालो महाप्रभुः निटिलाक्षः सहस्राक्षो दुर्निरीक्षः प्रतापनः महादंष्ट्रायुधः प्राज्ञश्चण्डकोपी सदाशिवः हिरण्यकंसोध्वंसे दैत्यदानवभञ्जनः गुणभद्रो महाभद्रो बलभद्रः सुभद्रकः करालो विकरालश्च विकर्ता सर्वकर्तृकः शिंशुमारस्त्रिलोकात्मा ईशः सर्वेश्वरो विभुः भैरवाडम्बरो दिव्यश्चाच्युतः कविमाधवः अधोक्षजोऽक्षरः शर्वो वनमाली वरप्रदः विश्वम्भरोद्भुतो भव्यः श्रीविष्णुः पुरुषोत्तमः अनघास्त्रो नघास्त्रश्च सूर्यज्योतिः सुरेश्वरः सहस्रबाहुः सर्वज्ञः सर्वसिद्धिप्रदायकः वज्रदंष्ट्रो वज्रणघो महानन्दः परन्तपः सर्वमन्त्रैकरूपश्च सर्वयन्त्रविदारणः सर्वतन्त्रात्मको व्यक्तः सुव्यक्तो भक्तवत्सलः वैशाखशुक्लभूतोऽस्थः शरणागतवत्सलः उदारकीर्तिः पुण्यात्मा महात्मा चण्डविक्रमः वेदत्रयप्रपूज्यश्च भगवान् परमेश्वरः श्रीवत्साङ्गः श्रीनिवासो जगद्व्यापी जगन्मयः जगत्पालो जगन्नाथो महाकायो द्विरूपभृतो परमात्मा परञ्ज्योतिर्निर्गुणश्च नृकेसरी परतत्त्वं परन्धाम सच्चिदानन्दविग्रहः लक्ष्मी नृसिंह सर्वात्मा धीरः प्रह्लादपालकः इदं लक्ष्मी नृसिंहश्च नाम्नामष्टोत्तरं शतौ त्रिसन्ध्यं यः पठेत् भक्त्या सर्वाभीष्टमवाप्नुयात्
श्रीलक्ष्मीनारसिंहाय नमो नमः विशेष पुष्पाभिषेकौ समर्पयामि। उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युर्नमाम्यहो वज्रनखाय विद्महे तीक्ष्णदग्गुष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात्। ॐ नमो ब्रह्मणे नमो अस्त्वग्नये नमः पृथिव्यै नमः ओषधीभ्यः नमो वाचे नमो वाचस्पतये नमो विष्णवे बृहते करोमि। ॐ शान्ति शान्ति शान्तिः। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। श्री लक्ष्मीनारसिंहस्वामिने नमो नमः विशेष सहस्रधाराभिषेको समर्पयामि। रुद्राभिषेको अस्तु पंचामृताभिषेको अस्तु साम्राज्य पट्टाभिषेको अस्तु। नरसिंहस्वामिने नमो नमः। शुद्धोदक स्नानं समर्पयामि। स्नानानन्तरं शुद्ध आचमनीयं समर्पयामि। वस्त्रम् ओम इवं वस्त्राणि वसावसाधे युवोर्च्छिद्रामन्तवो हसर्गाः अवादरतव्रतानि विस्मर्तेन मित्रावरुणासदेधे वस्त्रार्धे
पुष्पं परिकल्पयामि यज्ञोपवीतं परमं पवित्रं प्रजापतेः सहजं पुरस्तात् आयुष्यमक्रियं प्रथमं च शुभ्रं यज्ञोपवीतं बलमस्तु तेजः यज्ञोपवीतार्थे पुष्पं परिकल्पयामि गन्धद्वारान्दुरादर्शां नित्यपुष्टाङ्गरीषिणीं ईश्वरीगुं सर्वभूतानां तामिहोपक्वदे श्रियो श्रीगन्धादि परिमलद्रव्यं समर्पयामि आयुरेदे परायणे दूर्वारोहन्तपुष्पिणीः रथाश्च पुण्डरीकारसमुद्रस्य गृहा इमे अलङ्करणार्थे पुष्पमालिकान् समर्पयामि अथ अक्षतैः पुष्पैः पूजयामि ॐ अथाङ्गपूजा ओं केशवाय नमः पादौ पूजयामि गोविन्दाय नमः गुल्भौ पूजयामि इन्दिरापतये नमः जङ्घे पूजयामि अनघाय नमः जानुने पूजयामि जनार्दनाय नमः ऊरू पूजयामि विष्णुरश्रवसे नमः कटिं पूजयामि कुक्षिस्थाखिलभुवनाय नमः कुक्षिं पूजयामि लक्ष्मीवक्षस्थलालयाय नमः वक्षस्थलं पूजयामि शङ्खचक्रगदा पद्मधारिणे नमः हस्तान् पूजयामि कंबुकण्ठाय नमः कंठं पूजयामि पूर्णेन्द्रभवक्त्राय नमः वक्त्रं पूजयामि कुन्दकुट्मलदन्ताय नमः दन्तान् पूजयामि नासाग्रमौक्तिकाय नमः नासिकां पूजयामि सूर्यचन्द्राग्निनेत्रे नमः नेत्रे पूजयामि सहस्रशिरसे नमः शिरः पूजयामि श्रीलक्ष्मीनारसिंहस्वामिने नमः सर्वाण्यङ्गानि पूजयामि अथ अष्टोत्तरं ॐ नारसिंहाय नमः महासिंहाय नमः दिव्यसिंहाय नमः महाबलाय नमः उग्रसिंहाय नमः महादेवाय नमः स्तंभजाय नमः उग्रलोचनाय नमः रौद्राय नमः सर्वाद्भुताय नमः श्रीमते नमः योगानन्दाय नमः त्रिविक्रमाय नमः हरये नमः कोलाहलाय नमः चक्रिणे नमः विजयाय नमः जयवर्धनाय नमः पञ्चाननाय नमः वरस्मै ब्रह्मणे नमः अघोराय नमः घोरविक्रमाय नमः ज्वलन्मुखाय नमः ज्वालामालिने नमः महाज्वालाय नमः महाप्रभवे नमः निटिलाक्षाय नमः सहस्राक्षाय नमः दुर्निरीक्षाय नमः प्रतापराय नमः महादंष्ट्रायुधाय नमः प्राज्ञाय नमः चण्डकोपिने नमः सदाशिवाय नमः हिरण्यकसूध्वंसने नमः दैत्यदानव भञ्जनाय नमः गुणभद्राय नमः महाभद्राय नमः बलभद्राय नमः सुभद्रकाय नमः करालाय नमः विकरलाय नमः विकर्त्रे नमः सर्वकर्तृकाय नमः शिवसुमाराय नमः त्रिलोकात्मने नमः ईशाय नमः सर्वेश्वराय नमः विभवे नमः भैरवाडम्बराय नमः दिव्याय नमः अच्युताय नमः कविमाधवाय नमः धोक्षराय नमः अक्षराय नमः शर्वाय नमः वरमालिने नमः वरप्रदाय नमः विश्वम्भराय नमः अद्भुताय नमः भव्याय नमः श्री विष्णवे नमः वृढोत्तमाय नमः नखास्त्राय नमः नखास्त्राय नमः सूर्यज्योतिषे नमः सुरेश्वराय नमः सहस्रबाहवे नमः सर्वज्ञाय नमः सर्वसिद्धि प्रदायकाय नमः वज्रदंष्ट्राय नमः वज्रनखाय नमः महानंदाय नमः वरन्दवाय नमः सर्वमन्त्रैकरूपाय नमः सर्वेन्द्रविदारणाय नमः सर्वतन्त्रात्मकाय नमः व्यक्ताय नमः सुव्यक्ताय नमः भक्तवत्सलाय नमः वैशाखशुक्ल भूतोत्स्थाय नमः शरणागतवत्सलाय नमः उदारकीर्तये नमः पुण्यात्मने नमः महात्मने नमः चण्डविक्रमाय नमः वेदत्रयप्रपूज्याय नमः भगवते नमः परमेश्वराय नमः श्रीवत्साङ्गाय नमः श्रीनिवासाय नमः जगद्व्यापिने नमः जगन्मयाय नमः जगत्पालाय नमः महाकायाय नमः द्विरूपभृते नमः परमात्मने नमः परस्मै ज्योतिषे नमः निर्गुणाय नमः ऋकेशरणे नमः वरदत्वाय नमः सच्चिदानंद विग्रहाय नमः लक्ष्मी नृसिंहाय नमः धीराय नमः सर्वात्मने नमः प्रह्लादपालकाय नमः श्री लक्ष्मीनारसिंहाय नमो नमः अथ महालक्ष्मी अष्टोत्तरं ओं प्रकृत्यै नमः विकृत्यै नमः विद्यायै नमः सर्वभूत हितप्रदायै नमः श्रद्धायै नमः विभूत्यै नमः सुरभ्यै नमः वाच्यै नमः पद्मालयायै नमः पद्मायै नमः सुतये नमः स्वाहायै नमः स्वधायै नमः सुधायै नमः धन्यायै नमः हिरण्मयै नमः लक्ष्म्यै नमः नित्यपुष्टायै नमः विभावर्यै नमः आदित्यै नमः आदित्यै नमः दीप्तायै नमः वसुधायै नमः वसुधारिण्यै नमः कमलायै नमः कांतायै नमः कामाक्ष्यै नमः क्षीरोद संभवायै नमः अनुग्रहप्रदायै नमः बुद्धये नमः अनघायै नमः हरिवल्लभायै नमः शोकायै नमः अमृतायै नमः दीप्तायै नमः लोकशोक विनाशिन्यै नमः धर्मनिलयायै नमः करुणायै नमः लोकमात्रे नमः पद्मप्रियायै नमः पद्महस्तायै नमः पद्माक्ष्यै नमः पद्मसुन्दर्यै नमः पद्मोद्भवायै नमः पद्ममुख्यै नमः पद्मनाभप्रियायै नमः रमायै नमः पद्ममालाधरायै नमः देव्यै नमः पद्मिन्यै नमः
पद्मगन्धिन्यै नमः पुण्यगन्धायै नमः सुप्रसन्नायै नमः प्रसादाभिमुख्यै नमः चन्द्रायै नमः चन्द्रसहोदर्यै नमः चतुर्भुजायै नमः चन्द्ररूपायै नमः इन्दिरायै नमः इंदु शीतलायै नमः आह्लादरण्यै नमः पुष्टकै नमः शिवायै नमः शिवकर्यै नमः सत्यै नमः विमलायै नमः विश्वजनन्यै नमः दुष्टकै नमः दारिद्र्य नाशिन्यै नमः प्रीतिपुष्करिण्यै नमः शान्तायै नमः शुक्लमाल्याम्बरायै नमः श्रियै नमः भास्कर्यै नमः बिल्वनिलयायै नमः वरारोहायै नमः यशस्विन्यै नमः वसुन्धरायै नमः उदाराङ्गायै नमः हरिण्यै नमः हेममालिन्यै नमः धनधान्यकर्यै नमः सिद्धये नमः स्त्रैणसौम्यायै नमः शुभप्रदायै नमः नृपवेश्म गदानन्दायै नमः वरलक्ष्म्यै नमः वसुप्रदायै नमः हिरण्य सर्वदेवानां धूपोऽयं प्रतिगृह्यताम् श्रीलक्ष्मीनृसिंहाय नमः धूपम् आघ्रापयामि दीपाराधनौ ॐ उद्दीप्य स्वजातवेदो भग्धन्निरृतिं मम पशोगश्च मह्यमावह जीवनं च दिशो दिशा स्थापितदीपाराधनौ दर्शयामि धूपदीपानन्तरे शुद्ध आजमनीयं समर्पयामि अथ नैवेद्यम्